भूमिर्भूम राज्यौर्वरिणान्तरिक्षम् महित्वा उपस्थेते देव्यदितेऽग्निमन्नादमन्नाद्यायादधे आयङ्गौः पृश्निरक्रमीदसनन्मातरम् पुनः पितरम् च प्रयन्त्सुवः त्रिगुंशद्धामविराजति वाक्पतङ्गाय शिश्रिये प्रत्यस्य वहद्युभिः अस्य प्राणादपानत्यन्तश्चरतिरोचना व्यख्यन्महिषस्सुवः यत्त्वा आक्रुद्धः परो वपमन्युना यदवर्त्या सुकल्पमग्ने तत्तव पुनस्त्वोद्दीपयामसि यत्ते मन्युपरोक्तस्य पृथिवीमनुदध्वसे आदित्या विश्वे तद्देवावसवश्च समाभरन् मनोज्योतिर्जुषतामाज्यम् विच्छिन्नम् यज्ञगुम् समिमम् दधातु बृहस्पतिस्तनुतामिमन्नो विश्वे देवा इह मादयन्ताम् सप्तते अग्ने समिधः सप्त जिह्वा सप्त ऋषयः सप्त धाम प्रियाणि सप्तहोत्रा सप्तधात्वा यजन्ति सप्तयोनिरापृणस्वाघतेन पुनरूर्जा निवर्तस्व पुनरग्न इषायुषा पुनर्नः पाहि विश्वतः सहरय्या निवर्तस्वाग्ने पिन्वस्वधारया विश्वप्स्रिया विश्वतस्परी लेकः सलेकः सुलेकस्तेन आदित्या आज्यञ्जुषाणा वियन्तु केतः सकेतः सुकेतस्तेन आदित्या आज्यञ्जुषाणा वियन्तु विवस्वागुम् अदितिर्देव ज्योतिस्तेन आदित्या आज्यञ्जुषाणा वियन्तु मेदिनी देवी वसुन्धरा स्याद्वसुधा देवी वासवी ब्रह्मवर्चसः पितृणाम् श्रोत्रम् चक्षुर्मनः देवी हिरण्यगर्भिणी देवी प्रसूवरी रसने सत्यायने सीदा समुद्रवती सावित्री हनो देवी मह्यकी महाधरणी महोर्यतिस्था शृङ्गे शृङ्गे यज्ञे यज्ञे विभीषणी इन्द्रपत्नी व्याजने सुरसित इह वायुपरि जलशयने स्वयं धारा सत्यं धोपरि मेदिनी सोपरि धत्तङ्गाय विष्णुपत्नीं महीं देवीं माधवीं माधवप्रियाम् लक्ष्मीम् प्रियसखीम् देवीम् नमाम्यच्युतवल्लभाम् धनुर्धरायै विद्महे सर्वसिद्ध्यै च धीमहि तन्नो धरा प्रचोदयात् महीम् देवीम् विष्णुपत्नीमजूर्याम् प्रतीची मेनागुम् हविषा यजामः त्रेधा विष्णुरुरुगायो विचक्रमे महीम् दिवम् पृथिवीमन्तरिक्षम् तच्छ्रोणेति श्रव इच्छमाना पुण्यग्रश्लोकम् यजमानाय कृण्वती ॐ शान्तिः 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 ॐ